गुरुभ्यो नमः। चतुर्थोऽध्यायः ध्यानम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशकमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुः प्रणतिनम्रशिरोदरां सा वाग्विः प्रहर्ष पुलकोद्गमचारुदेहाः देव्या ययातयमिदं जगदात्मशक्त्या निःशेषदेवगणशक्ति समूहमूर्त्या तामम्बिकामखिल देवमहर्षिपूज्यां भक्त्या नतास्म विददातु शुभानि सा नः। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिका किल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धां सदा कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगदां त्रिगुणापि दोषैर्नान्यायसे हरिहरादिभिरप्यपारा सर्वाश्रया किलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मकेषु देवी। स्वाहा स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे तव मद एव जनैस्वदा च तव मद नो त्वमद स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैस्वदा च। या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्त समस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्घ्यजुषां निधानम् उद्गीतरम्यपदपाटवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगदां परमार्तिहन्त्री मेधासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारि हृदयैककृतादिवासा
गौरी त्वमेव शशिमौलीकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बाणुकारि कनकोद्गमकान्तिकान्तम् अध्यद्भुतं प्रकृतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम् उद्यच्च शाङ्खसदृशच्च वियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञानमेतदधुनैव यदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृदात्म च भृत्य साधारा येषां सदाभ्युदयता भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदाननु देवि तेन दुर्गा स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृतामदिमदीव शुभं ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्थचित्ता एभिर्हदैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिनोषि शस्त्रम् लोकान् प्रयान्तु रिपवोभिः शस्त्रभूता इत्थं मतिर्भवति तेष्वपीतेति साध्वी खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागदा विलयमं सुमदिन्दुकण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्य मतुल्यमन्यैः वीर्यं च हन्तु हृददेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्तम् केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणाभयमभ्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां ततेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच
एवं स्तुतासुरैर्दिव्यैर्कुसुमैर्नन्दनोद्भवैः अर्चिता जगदां दात्री तथा गन्धानुलेपनैः भक्त्या समस्तैर्दशैर्दिव्यैर्दूभ्यैस्तुधूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्योवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेताः परमापदः यश्च मध्यस्थवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्दिविभवैर्धनधारादिसम्पदां वृद्धयेऽस्मत्प्रसन्नात्वं भवेत्ता सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवै जगदोर्ते तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हृता नृप इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरीदेहात् सा समुद्भूता यथाभवत् वदाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ज्ञातं यथावत् कथयामि मे ते। ह्रीं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः।